सर्वेभ्यो नमः। संस्कृत नाट्य साहित्यस्य विकास यात्रा विचार्यते तावत्। रूपकम् इति शब्दः प्रायशः शास्त्रेषु प्रयुज्यते। यदस्माभिः भाषासु आधुनिकभाषासु नाटकम् इत्यभिधीयते। आङ्ग्लभाषायां ड्रामा इति यत् कथ्यते वा तस्य कृते नाट्यशास्त्रपरम्परायां रूपकपदं शास्त्रकारैः प्रायोजि। क्वचित् उपलक्षणेन प्राधान्येन व्यपदेशाः भवन्ति इति न्यायेन वा नाटकम् इति पदमपि रूपकस्य कृते प्रयुज्यते। क्वचित् नाट्यशास्त्रेऽपि अभिनवभारत्यामपि वा एतादृशाः प्रयोगाः दृश्यन्ते। वास्तविकः शब्दस्तु रूपकम् इत्येव रूपकशब्द एव वर्तते। किं नाम तावद् रूपकम्? नाट्यस्यैव नामान्तरं रूपकम्। अवस्थानुकृतिर्नाट्यं रूपं दृश्यतयोच्यते। जीवनस्य नाना अवस्थाः सुखदुःखसमन्विताः याः भवन्ति तासाम् अनुकृतिः नाट्यं भवति। लोकवृत्तानुकरणं नाट्यमेतन्मया कृतम् इति भरतमुनेः उक्तिर्वर्तते। एतदेव नाट्यं यदा दृश्यं भवति, मञ्चे प्रयुज्यमानं यदा स्यात् तदा तत्र रूपम् आविर्भवति। रूपस्य आविर्भावात् तद् रूपकम् इति कथ्यते। तत्र दृश्यत्वम् आपाद्यते, दृश्यता तत्र भवति। काव्यं तावद्विविधं, श्रव्यं च दृश्यं च। श्रव्यकाव्यं यत् कविः पठति रसिकाः शृण्वन्ति। श्रव्यत्वात् तत् श्रव्यं भवति। महाकाव्यं, खण्डकाव्यं, मुक्तकं, कुलकः, कोशः, सङ्घातः, नानाभेदाः श्रव्यकाव्यस्य सन्ति। यदि रङ्गमञ्चे प्रयुज्यते, नाट्यशालायां प्रयुज्यते, तर्हि काव्ये दृश्यता आविर्भवति। दृश्यत्वात् तत्र रूपं भवति। चाक्षुषं प्रत्यक्षं भवति तस्य। अतएव तदेव रूपकम् इति कथ्यते। रूपकस्य 10 भेदाः नाट्यशास्त्रे प्रतिपादिताः। नाटकं प्रकरणं भाणं व्यायोग समवकार डिम्म इहा मृग अंक वीथि प्रहसनम् इति 10 भेदाः प्रतिपादिताः। तेषु नाटकं तावत् आद्यम्। एतेषु भेदेषु न केवलम् आद्यं प्रथमतया परिगणितम्, अपि तु सर्वेषु रूपकेषु नाटकं तावत् मुख्यत्वम् आवहति। अतएव क्वचित् रूपकसामान्यस्य कृतेपि नाटकम् इति संज्ञा प्रयुज्यते। इयं या यात्रा अत्र तावत् विचार्यते, संस्कृतनाट्यस्य विकासयात्रा। रूपकसाहित्यस्य संस्कृते विकासस्य वा या कथा अस्माभिः अत्र प्रतिपाद्येत, सा विकासयात्रा तावत् परा 5,000 वर्षेषु प्रसृता वर्तते। 5,000 कालावधौ वा सा नाट्य विकासयात्रा संस्कृते विस्तारिता वर्तते। अतएव तत्र परसहस्रं नाटकानि प्रणीतानि, रूपकाणि वा प्रणीतानि महाकविभिः। यानि रूपकाणि नाम्ना ज्ञायन्ते तेषां केवलं नामग्रहणेऽपि होराद्वयं होरात्रयं वा क्षपितं स्यात्। अतएव समग्रस्य नाट्यसाहित्यस्य विकासयात्रा स्वल्पेन कालेन प्रतिपादयितुं तु न शक्यते, किन्तु संक्षेपेण तस्य क्षणच्छविः ग्लिम्स् किञ्चित् मया प्रस्तूयते। संस्कृतनाट्यस्य विकासयात्रा प्रायशः अस्माभिः 5 चरणेषु
प्रतिपादयितुं शक्यते। अस्याः विभाजनं पञ्चचरणेषु पञ्चसोपानेषु वा। इयं या विकासयात्रा, इदं यद् ऊर्ध्वारोहणं संस्कृतनाट्यस्य समजनि, तदूर्ध्वारोहणं पञ्चसोपानेषु प्रतिपादयितुं शक्यते। पञ्चचरणेषु वा इयं विकासयात्रा सम्पन्ना इति वक्तुं शक्यते। संस्कृतसाहित्यम् आवेदिककालात् एकविंशशतकं यावत् निरन्तरं विकसमानम् आस्ते। विकसनशीलं विकासशीलं वा निरन्तरं वर्तते, तत्र अधोगतिर्नाभूत् इति मम मतं वर्तते, ध्रुवं मम मतं वर्तते। प्रमाणैः मया साधितमपि वर्तते। तस्य चर्चा इदानीं न क्रियते, किन्तु उद्भवकालः, स्थापनाकालः, विकासकालः, विस्तारकालः, आधुनिककालश्च इति पञ्चचरणानि भवन्ति संस्कृतनाट्यस्य विकासयात्रायाः। पञ्चसोपानानि वा अस्य ऊर्ध्वारोहणगतेः सन्ति। तत्र उद्भवकालः, यः खलु उद्भवकालः वर्तते, स तु परसहस्रं वर्षेभ्यः प्राचीनः। विक्रमपूर्वस्य या प्रथमसहस्राब्दी वर्तते, ईसातः प्राक्, विक्रमतः प्राग् वा या प्रथमसहस्राब्दी वर्तते, तस्याः प्रथम ईसापूर्व सहस्राब्द्याः प्राग् यावान् कालः, सः कालः संस्कृतनाट्यस्य उद्भवकालः वर्तते। अनन्तरं स्थापनाकालः। अयं कालः ईसा पूर्वं या प्रथम सहस्राब्दी वर्तते, सा प्रथम सहस्राब्दी ईसापूर्वकालस्य स्थापनाकाल इति वक्तुं शक्यते। अत्र भासः, सुबन्धुः, कालिदासः इत्येते महान्तो नाट्यकाराः, रूपककाराः वा प्रादुरभवन्। नटसूत्रं शिलालिना प्रणीतं, भरतमुनिना च नाट्यशास्त्रं प्रणीतम् इति स्थापनाकालः संस्कृतनाट्यस्य विकासयात्रायाः अयं कालः वर्तते। तृतीयं चरणं, तृतीयं वा सोपानं संस्कृतनाट्यस्य ऊर्ध्वारोहणगतेर्विकासयात्रायाः वा वर्तते। ईसा अनन्तरं, विक्रमानन्तरं वा प्रथमसहस्राब्दी, प्रथमशतीतः दशमशताब्दीं यावत् प्रायशः सहस्रं वर्षाणां यः कालः वर्तते, स विकासकालः। अत्र अश्वघोषः, चतुर्भाण्याः बाणाः, मृच्छकटिकं, मुद्राराक्षसं, वेणीसंहारं, कुन्दमाला, भगवदज्जुकं, मत्तविलासप्रहसनं, श्रीहर्षस्य रूपकाणि, भवभूतेः रूपकाणि, मुरारेरनर्घराघवं, तापसवत्सराज राजशेखरस्य रूपकाणि, क्षमीश्वरस्य रूपकद्वयम्, एवमेव अन्येपि परशतं रूपकाणि महाकविभिः अस्मिन् विकासकाले सहस्राब्दानाम् अवधौ प्रसृते प्रणीतानि। अनन्तरं विस्तारकालः। ईसायाः, विक्रमस्य वा दशमैकादशशताब्द्योरनन्तरम् अष्टादशशतकं यावत्, अष्टादशीं शताब्दीं यावत् यः कालः वर्तते, प्रायशः 800 वर्षाणां, 900 वा वर्षाणां, सः विस्तारकालः। अस्मिन् नवीनाः प्रयोगाः सञ्जाताः, नवीनाः विधाः रूपकेषु आविर्भूताः, लोकनाट्यस्य सामीप्यं गृहीतवत् दृश्यते। गृह्णाति वा संस्कृत
नाट्यम् इति विस्तारकाले काचन अभूतपूर्वा समुन्नतिः संस्कृतनाट्ययात्रायाः समजनि अनन्तरं च आधुनिककालः ऊनविंश एकविंश शताब्दीषु अयं कालः प्रसृतः वर्तते। एवं निरन्तरम् अभ्युदयशीलं संस्कृतनाट्यसाहित्यम् अभवत् पञ्चसहस्रादप्यधिके कालावधौ इति। उद्भवकालः यः वर्तते प्रथमः यत्र संस्कृतनाट्यस्य प्रादुर्भावः सञ्जातः तस्यापि त्रीणि चरणानि व्याख्यातुं शक्यन्ते। अंकुरणं, प्रस्फुटनं, प्ररोहश्च। यथा बीजे निक्षिप्ते तत्र अंकुरः प्रादुर्भवति, भूम्यां यदि बीज निधीयते, क्षिप्यते वा उप्यते वा तर्हि प्रथमम् अंकुरः प्रादुर्भवति, अनन्तरम् अंकुरः प्रस्फुटति, अनन्तरं च प्ररूढः भवति, पादपायते। एतेन उद्भवः तस्य पादपस्य जातः इति वयं यथा कथयामः तथैव संस्कृतनाट्यपादपः अंकुरितः, प्रस्फुटितः, प्ररूढश्च इति। ईसापूर्वस्य या प्रथमसहस्राब्दी वर्तते ततोपि प्रागैतिहासिककालः, वैदिककालः इति कालद्वयं तत्र विश्रान्तं वर्तते, यत्र नाट्यस्य अंकुरणं, प्रस्फुटनं, प्ररोहश्च संस्कृतपरम्परायां सञ्जातः। कथम् इयं प्रक्रिया घटिता इति विषयमधिकृत्य नानामतानि सन्ति विदुषाम्। केचित् पाश्चात्याः कथयन्ति यत् हीरो वर्शिप्, वीरपूजायाः या परम्परा आसीत् तया परम्परया संस्कृतनाट्यं प्रवर्तितम्। अपरे कथयन्ति यत् ऋतुचक्रस्य प्राकृतिकपरिवर्तनस्य वा यत् सिद्धान्तः, ऋतूनाम् आवर्तनं भवति, चक्रार्पङ्क्तिरिव ऋतुपङ्क्तिः गच्छति, वसन्त, ग्रीष्म, हेमन्त इत्यादयः ऋतवः आयान्ति। तो यथा कालः विपरिवर्तते ऋतूनां चङ्क्रमणेन सह, एतस्य कालस्य चित्रणं कुर्वन्ति स्म प्राचीनकाले ये आद्य संस्कृतौ ये अस्माकं पूर्वजाः आसन्। तेषां या प्रवृत्तिः ऋतुचक्र निरूपणस्य आसीत् तया नाट्यं प्रवर्तितम् इति कीथ प्रभृतयः आमनन्ति। नृत्यात् संस्कृतनाट्यं प्रादुर्भूतम् इति मैकडॉनल् प्रभृतयः कथयन्ति। पुत्तलिका नाट्येन, पपेट् थियेटर् इत्यस्मात् संस्कृतनाट्यं प्रादुर्भूतम् इति शङ्करपाण्डुरङ्ग पण्डितेन 1787 वर्षे सिद्धान्तः प्रत्यपादि। तदनन्तरं पिशल् महोदयेनापि पुत्तलिका नाट्यात् संस्कृतनाट्यं प्रादुर्भूतम् इति मतं प्रतिपादितं। शङ्करपाण्डुरङ्ग पण्डितः महान् पण्डितः आसीत्, तेन प्रथमम् अयं सिद्धान्तः प्रतिपादितः। किन्तु पाश्चात्यानां प्रति अस्माकं तथा अंधश्रद्धा प्रवर्तते यत् पिशिल् नाम्नैव मतमिदम् उद्ध्रियते। संस्कृतनाट्यविषयकानि यानि पुस्तकानि सन्ति शङ्करपाण्डुरङ्ग पण्डितं न स्मरन्ति विद्वांसः इति कश्चन चतुर्थं मतं। किञ्चित् चतुर्थं मतं वर्तते छायानाट्यात् शेडो प्ले इत्यस्मात् संस्कृतनाट्यं प्रादुर्भूतम् इत्यपि मतं वर्तते। पिशल् महोदयेनैव, शर्मण्यदेशीयः विद्वान् आसीत् पिशल् महोदयः, तस्यैव इदमपि मतं वर्तते, वैकल्पिकं मतं। तत्र प्रमाणानि तैः दीयन्ते, विस्तरेण विचारः न क्रियते। इतिहासकाव्येभ्यः संस्कृतनाट्यं प्रादुर्भूतं। रामायणमहाभारताभ्याम् इतिहासकाव्याभ्याम् अथवा आख्यानगायनस्य या परम्परा इतिहासकाव्यानाम् आसीत् तया निष्पत्तिः सञ्जाता संस्कृतनाट्यस्य इति एकं मतं वर्तते। मनमोहन घोष महोदयः अस्य प्रतिपादकः वर्तते। उत्सवपरम्परा या आसीत् तया संस्कृतनाट्यं प्रादुर्भूतम् इति अपरं मतं वर्तते।
वैदिकयज्ञात् संस्कृतनाट्यं प्रादुर्भूतं विकसितं च इति अन्यद्मतं वर्तते। ममापि तत्र आस्था वर्तते। भरतमुनिना तु चतुर्भ्यो वेदेभ्यः तत्र नाट्यवेदस्य उत्पत्तिः नाट्यशास्त्रे प्रथमाध्याये एव प्रतिपादिता। जग्राह पाठ्यं ऋग्वेदात् सामभ्यो गीतिमेव च यजुर्वेदाद् अभिनयान् रसान् अथर्वणादपि। ऋग्वेदात् पाठ्यं यद् लिपिबद्धं काव्यं भवति नाट्यस्य तद् ऋग्वेदात् गृहीतं, यत्र संवादाः भवन्ति। सामवेदात् संगीतं, सामभ्यो गीतिः, यजुर्वेदाद् अभिनयान्, रसांश्च अथर्वणात् अथर्ववेदाद् वा आदाय पंचमो नाट्यवेदः ब्रह्मणा सृष्टः इति भरतमुनिना उक्तः। वैदिककाले यज्ञस्य या परंपरा, यज्ञानुष्ठानस्य या परंपरा, तस्यां यज्ञानुष्ठान पद्धत्यां याज्ञिके विधौ वा अभिनयस्य तत्त्वानि बहूनि आसन्। एतत् अभिनवगुप्तेन विस्तरशः अभिनवभारत्यां प्रतिपादितं, यत् कथं यजुर्वेदाद् अभिनयतत्त्वं निष्पद्यते। तत्र याज्ञिकविधानं यत् प्रतिपादितं, मन्त्राणां पाठकाले हस्तसञ्चालनं भवति, किन्तु प्रदक्षिणा या क्रियते वेदीं परितः, यज्ञवेदीं परितः, तत्र कथं भावना क्रियते। यदत्र देवाः सन्ति, अस्माकं पादः अत्र प्रतिष्ठितं विष्णुं न स्पृशेत् इति धिया किञ्चित् विचलनं कृत्वा परिक्रमां प्रदक्षिणां वा कुर्मः इति भावना सहितं ते अध्वर्यवः प्रदक्षिणां कुर्वन्ति इत्यादयः विधयः, याज्ञिकविधयः यजुर्वेदे ये वर्णिताः सन्ति ते अभिनयात्मकाः सन्ति। तत्र कल्पना भवति, यदत्र देवः वर्तते, अत्र याज्ञिकीया भावना वर्तते। यदस्माकं सीमितः यः अहङ्कारः, तस्य आहुतिः अस्माभिः प्रदीयते चेतनायाः आनन्त्यसम्पादनाय। सैव भावना तत्र संस्कृतनाट्येऽपि प्रतिपादिता। अत एव संस्कृतनाट्यस्यापि सैव भावना वर्तते। अतएव यज्ञेन संहितम् एतद् रङ्गदेवतपूजनं। समग्रमपि नाट्यं रङ्गे प्रतिष्ठापिताः, रङ्गमञ्चे प्रतिष्ठापिताः ये देवाः सन्ति, तेषां पूजनं नाट्यं भवति। तदेव नाट्यं यज्ञसंहितं वर्तते, यज्ञात्मकं यज्ञरूपं वा वर्तते इति भरतमुनिना कथितम्। अतएव यज्ञेन सारूप्यं यज्ञाच्च वैदिक यज्ञस्य ये ये विधयः सन्ति, तेभ्यः संस्कृतनाट्यस्य तत्र तदाकारिता वर्तते। तत एव संस्कृतनाट्यस्य तत्र प्रादुर्भावः सञ्जातः। वेदेषु ऋग्वेदे विशेषतः संवादसूक्तानि सन्ति। यमयमी सूक्तं वर्तते, विश्वामित्रनद्याः सूक्तं वर्तते। तत्र विश्वामित्रः नदीद्वयं प्रति संवादान् वक्ति। पुरूरवोर्वशी सूक्तं वर्तते, तत्र पुरूरवसः उर्वश्याश्च संवादः वर्तते। अत्यन्तमेव कारुणिकं मार्मिकं सूक्तं तद् वर्तते। तस्य कथा शतपथब्राह्मणे विस्तरेण प्रतिपादिता। तामेव कथामादाय कालिदासेन विक्रमोर्वशीयं नाटकं प्रणीतम्। एवं वेदेषु नाट्यस्य बीजं निक्षिप्तं, तदेव अंकुरितं प्ररूढं च संस्कृतनाट्यस्य विकासयात्रायाम्। अत एव यः ईसाया विक्रमस्य वा पूर्वं या प्रथम सहस्राब्दी वर्तते, ततोपि प्राग् यः कालः वर्तते, यत्र प्रागैतिहासिककालः, यस्मिन् गुहायां मानवाः निवसन्ति स्म, तासु गुहासु तैः शैलचित्राणि अंकितानि। यथा भीमबेटका गुहाः सन्ति, तेषु प्रायशः 40,000 प्राचीनानि चित्राणि, शैलचित्राणि तत्र सन्ति। तेषु नाट्यरूपता अपि दृश्यते तेषु चित्रेषु। अन्यत्रापि एतादृशानि शैलचित्राणि अन्येषु स्थलेषु अपि भारते वर्तन्ते। ते अत्यन्तमेव प्राचीनानि सन्ति तानि चित्राणि। ततः आरभ्य वैदिककाले यदा ऋग्वेदः, तत्र ऋग्वेदमन्त्राः
ऋषिभिः साक्षात् क्रियन्ते स्म। यदा याज्ञिकविधयः सम्पाद्यन्ते स्म तस्मिन् काले प्रागैतिहासिककाले यद् अंकुरणं जातं तद् अंकुरणं प्रस्फुटितं, सः अंकुरः प्रस्फुटितः अनन्तरं च प्ररूढः इति काचन उद्भवस्य प्रक्रिया वर्तते। अस्मिन्नेव काले वैदिक आख्यानेभ्यः वैदिकाख्यानानां नाट्यरूपतापि अस्माभिः विलोक्यते। यतोहि अश्वमेधे सम्पाद्यमाने अश्वः विमुच्यते। एक वर्षं यावत् सः अश्वः चक्रवर्ती क्षेत्रे चङ्क्रम्यते, भ्रमणं करोति। एक वर्षं यावत् यस्मिन् स्थले यज्ञारम्भः सञ्जातः, यज्ञमण्डपः यत्र वर्तते मूलतः, तत्र आख्यानानां निरन्तरं प्रतिदिनं प्रस्तुतिर्भवति इति कल्पसूत्रग्रन्थेषु ब्राह्मणग्रन्थेषु च अश्वमेधविधौ प्रतिपादितं। तो यानि यानि आख्यानानि तत्र पठ्यन्ते प्रस्तूयन्ते तेषु नाट्यरूपता वर्तते। आख्यानसत्तां तल्लभते यद्यभिनयन् पठन् गायन् ग्रन्थिक एकः कथयति इति भोजेन परस्तादाख्यानस्य लक्षणं कृतं यत् कापि या कथा वर्तते, प्रचलिता या कथा वर्तते, सा आख्यानरूपतां लभते यदि पाठेन सह अभिनयोऽपि क्रियते, गानमपि क्रियते, संगीतं तत्र योज्यते, तदाख्यानं भवति। आख्यानं नाट्यरूपमेव भवति। अश्वमेधे प्रवर्तमाने एक वर्षं यावत् 6,300 आख्यानानां प्रस्तुतिः क्रियते स्म। 6,300 दिनानि यावत् वर्षं यावत् तानि सर्वाणि आख्यानानि नाट्यरूपाणि सन्ति इति कीदृशी महती परंपरा वैदिककाले संस्कृतनाट्यस्य विकसिता इति अस्माभिः अत्र प्रत्यक्षमेव एतेषु विवरणेषु विलोक्यते। नाट्यमपि तत्र साक्षात् नाट्यमपि अभिनीतं, नैकपात्रसमन्वितं संवादबहुलं नाट्यमपि तत्र वैदिककाले प्रयुक्तं। कानिचित् यज्ञानुष्ठानानि तादृशानि भवन्ति यत्र संवादाः अभिनीयन्ते। सोमयागविधौ महाव्रतविधौ वा ब्रह्मचारी पुंश्चली संवादः, सः संवादस्तु नाट्यरूपः वर्तते। ब्रह्मचारी अस्मिन् कोणे तिष्ठतु, पुंश्चली अस्मिन् कोणे तिष्ठतु, उभौ परस्परम् आक्षिपतः परस्परम् अपशब्दैः संबोधयतः तयोः संवादाः तत्र कात्यायनश्रौतसूत्रे लाट्यायनश्रौतसूत्रे वा प्रदत्ताः सन्ति। एवमेव अध्वर्युसोमविक्रयी संवादः, स संवादोऽपि कात्यायनश्रौतसूत्रे लाट्यायनश्रौतसूत्रे च उल्लिखितः वर्तते। तस्यापि संवादाः तत्र प्राप्यन्ते। अत्यन्तमेव रुचिकरं प्रहसनवत् तत्संवादः वर्तते। कश्चन सोमविक्रयी सोमलतां विक्रीणाति, अध्वर्युश्च क्रीणाति। क्रेतृविक्रेतृ मध्ये यः संवादः भवति, यत् कथं विक्रयः क्रियते, कियन्मूल्यं वर्तते इति तत्र बार्गेनिंग भवति इति एतादृशः संवादः तत्र रोचकः संवादः वर्तते इति एतादृशः संवादः याज्ञिके विधौ अभिनीयन्ते स्म। पृथक् रूपेण सुपर्णाध्यायः इति वैदिकभाषायां विरचितं नाट्यमपि प्राप्तम्। तत् विदेशे प्रकाशितम् आसीत् पूर्वम्। इदानीं प्रतिष्ठितेन विदुषा दयाचरणत्रिपाठिना भारतीयमपि संस्करणं तस्य प्रकाशितम्। ईसातः 1000 वर्ष पुरातनं 1000 BC ततोपि प्राग् वा विरचितं तत् वैदिकभाषायां विरचितं नाटकं वर्तते। विश्वसाहित्यस्य प्राचीनतमं नाटकं। वस्तुतः
वक्तुं शक्यते तत् सुपर्णाध्याय इति नाटकम्। ऋग्वेदस्य खिलभागः असौ परम्परायाम् उल्लिखितः। गरुडः कथं स्वर्गं गत्वा स्वर्गमाक्रम्य अमृतकलशम् आनिनाय इति कथा तत्र नाट्यरूपेण चित्रिता वर्तते। तत्र संवादाः सन्ति। कद्रुविनतयोः मध्ये संवादः, उभौ ऐरावतम् अश्वम् अवलोकयतः उभयोर्मध्ये विवादः भवति। ते विवादसंवादाः अपि विवादः कथं भवति तस्य संवादाः अपि अत्र प्रदत्ताः सन्ति। अनन्तरं च गरुडः कथम् उड्डयते, स्वर्गं याति, स्वर्गे इन्द्रेण संवादः, अनन्तरं च अमृतकलशस्य हरणम् इति कथा, रुचिकरी कथा तत्र नाट्ये चित्रिता वर्तते। संवादाः वैदिकभाषायां सन्ति। गद्यात्मकाः संवादाः स्वल्पाः एव सन्ति। मन्त्राः सन्ति, ये पठ्यन्ते गीयन्ते वा। नाट्यं प्रचलति, मन्त्राः पठ्यन्ते। विनता कथयति आनुदीदिहीशे उत मदेन माद्यसि। कद्रुः कथयति किम् आपश्यसि, यद्यश्वशेतो यदि वापि कृष्णः, किन्नु केन नु कथं नु पश्यसि। विनता अनृतं वै वदसि कद्रुकाणे प्रतिघ्रष्टदर्शने, सर्वं श्वेतमहं मन्ये नास्य कृष्णोऽस्ति कश्चन इति विवादः उभयोर्मध्ये कद्रुविनतयोर्मध्ये भवति। कद्रुः छलेन विनतां पराजिज्ञे, तेन विनतायाः दासीत्वम् आपतितम् इति कथाया महाभारते परस्तात् प्राप्यते। ततः प्राक् वैदिकनाटकं वैदिकभाषायां विरचितम्। एनां कथामाश्रित्य अस्माभिः एतत् नाटकं प्रकाशितम्। इन्दिरागान्धी कलाकेन्द्रतः भारतीयं संस्करणम् एतस्य नाटकस्य विशदभूमिकया संवलितं प्रकाशितचरं वर्तते। इन्द्रमहोत्सवावसरे अस्य नाट्यस्य अभिनयः विधीयते स्म इति गयाचरण त्रिपाठिनाम् अनुमानं वर्तते। अन्यदपि एकम् आख्यानं सामवेदस्य खिलभागत्वेन प्राप्यते, अमृताहरणं। यथा सामवेदे ऋग्वेदस्यैव मन्त्राः सन्ति, ते मन्त्राः गीयन्ते, अतएव साम इति नाम्ना ते सङ्कलिताः सन्ति। तथैव इदं यद् नाटकं वर्तते, इदं यद् रूपकं वर्तते सुपर्णाध्याय इति, तस्यैव सामगानपरम्परायाम् अमृताहरणम् इति संज्ञा सञ्जाता। तदपि गद्यबन्धैः सह सामगायनमन्त्राः तत्र सन्ति इति काचन अत्यन्तं प्राचीना परम्परा संस्कृतनाट्यस्य वर्तते। ये पाश्चात्याः कथयन्ति यत् ग्रीक देशस्य नाट्यपरम्परया प्रभावितं संस्कृतनाट्यम् इति तु तद् मिथ्यावादः एव सः वर्तते। यतोहि एतावती प्राचीना परम्परा ग्रीकनाट्यस्यापि वस्तुतः न वर्तते। ईसातः 1000 वर्षं पुरातनी वा ततोपि पुरातनी वा या परम्परा भारतीयनाट्यस्य संस्कृतनाट्यस्य वर्तते, तावती पुरातनी परम्परा ग्रीकदेशस्य नास्ति। इयं या इदं यद् अंकुरण नाम चरणं वर्तते, अंकुरणं नाम प्रथमं सोपानं संस्कृतनाट्यपरम्परायाः उद्भवकाले सम्पन्नं। तत्र अस्माभिः दृष्टं यद् संस्कृतनाट्यपादपः सुपुष्टः पादपः कथं प्ररूढः। अनन्तरं द्वितीयः यः कालः वर्तते स्थापना कालः। तत्र भरतमुनिना तस्मिन् काले ततः किञ्चित् प्राग् वा समुद्रमन्थन समवकारः त्रिपुरदाहो नाम डिमः इति नाट्यद्वयं तेन प्रायोजि। तन्नाट्यद्वयं वस्तुतः लिखितरूपेण नैव प्राप्यते, नाट्यशास्त्रे विवरणम् अस्माभिः प्राप्यते। यत् कीदृशं समुद्रमन्थनम् आसीत्, तस्य कथं प्रयोगः भरतमुनिना कृतः। एवमेव त्रिपुरदाह डिमः, त्रिपुरासुरवधस्य त्रिपुरदाहस्य वा कथा यत्र चित्रिता। समुद्रमन्थनसमवकारे अमृतस्य प्राप्तिः कथं समुद्रस्य मन्थनेन देवैः असुरैः कृता इति कथा काचन चित्रिता वर्तते। आरभटी वृत्तिप्रायाणि रूपकाणि तदानीम् अभिनीयन्ते स्म इति
अस्माभिः अवलोक्यते। तस्मिन् स्थापनाकाले शिलालिना नटसूत्रं प्रणीतम्। पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः इति पाणिनेरुल्लेखात् ज्ञायते यत् कश्चन वैदिकः आचार्यः वैदिकः ऋषिः शिलालिर्नाम नटसूत्रं नाम ग्रन्थं शास्त्रग्रन्थं प्रणीतवान्। नटानां कृते सूत्रं नटसूत्रं। वैदिककाले यज्ञसम्पादनविधौ नटाः नर्तकाः आहूयन्ते। तो ते कथं व्यवहरन्तु, कथं नाट्यप्रस्तुतिः कुर्वन्तु इति निर्देशाय, तेषां शिक्षणाय शिलालिना वैदिकेन ऋषिणा नटसूत्रं विरचितं स्यात् इति मम अनुमानं वर्तते। किन्तु नटसूत्रं तन्न प्राप्यते। बहवः वैदिकग्रन्थाः विलुप्ताः सन्ति। बहूनि सूत्राणि, बहवः सूत्रग्रन्थाः अपि विलुप्ताः सन्ति। तेषु अयमपि वैदिकः ग्रन्थः आसीत्। स्थापनाकाले ईसातः पूर्वं प्रथमा या सहस्राब्दी वर्तते, तस्मिन् काले ततः किञ्चित् प्राग् वा विरचितम् इदं सूत्रं स्यात्। अनन्तरं च नाट्यशास्त्रं सङ्कलितम् ईसातः पूर्वं द्वितीये तृतीये वा शतके, 2nd-3rd सेञ्चुरी BC काले वा भरतमुनि प्रणीतं नाट्यशास्त्रं संहितारूपेण समागतम् इति। स्थापनाकाले शास्त्रपरम्परापि, नाट्यविषयकसौन्दर्यशास्त्रविषयकचिन्तनपरम्परापि परिपुष्टतां गता। नटमण्डल्योऽपि सङ्गठिताः। कौटिल्ये अर्थशास्त्रे, वात्स्यायनस्य कामसूत्रे च कथं भ्रमणशीलाः या नटमण्डल्यः भवन्ति, ता कथं नगरे आगत्य, राजधान्यां वा आगत्य नाट्यं सम्पादयन्तु, नाट्यं प्रयोजयन्तु इति निर्देशाः कौटिल्येन वात्स्यायनेन च दत्ताः सन्ति। पक्षस्य मासस्य वा अहनि सरस्वती भवने समाजः स्यात् इति वात्स्यायनस्य सूत्रं वर्तते। प्रत्येकं नगरे सरस्वती भवनं भवेत्, तत्र समाजः भवेत्, तत्र सङ्गीतं, गोष्ठी आयोजनानि भवन्तु। तत्र पक्षस्य निर्धारिते दिवसे, मासस्य वा निर्धारिते दिवसे नाटकमपि रूपकमपि प्रयुक्तः स्यात्। ये अन्येभ्यः नगरेभ्यः मण्डल्याः आगच्छन्ति तेऽपि तत्र प्रयोगं दद्युः इति वात्स्यायनः कथयति। अतः एतादृशी स्थितिः अस्मिन् काले, स्थापनाकाले अस्माभिः दृश्यते यत् रामायणं महाभारतं तत्र जे गीयते तस्य आख्यानस्य गानं भवति। तेन नाट्यस्य परम्परापि वरीवर्धते। नटमण्डल्यः यत्र तत्र नाट्यं प्रयुञ्जते। एवं च पतञ्जलिनापि महाभाष्ये शोभनिका कथं पटं दर्शयन्ति, तत्र पटं दर्शयन्तः, पटे चित्राणि सन्ति, तानि चित्राणि दर्शयन्तः ते कथावर्णनं कुर्वन्ति। एवमेव ग्रन्थिकाः पठन्ति। कंसवधं बलिबन्धं वा ते कारयन्ति, अथवा कंसवधस्य बलिबन्धस्य आख्यानं ते पठन्ति ग्रन्थिकाः। तत्रापि नाट्यरूपता भवति इति महाभाष्ये पतञ्जलिना निरूपितम्। एवं च नाट्यपरम्परा स्थापनाकाले समृद्धिं यान्ति अस्माभिः दृश्यते। तत्रैव भाससदृशः अत्यन्तमेव महान् नाट्यकारः प्रादुर्भूतः। प्रायशः ईसातः पूर्वं 4थे-5मे वा शतके भासस्य कालः वर्तते इति मम मतिः। तत्र विवादः भूयान् वर्तते। तस्य 13 रूपकाणि ज्ञायन्ते, तत्रापि विवादः वर्तते। एतानि रूपकाणि भासप्रणीतानि सन्ति वा न वा? स्वप्नवासवदत्तं, प्रतिज्ञायोगन्धरायणं, दरिद्रचारुदत्तम्, अविमारकं च। एतानि 4 रूपकाणि लोककथाश्रितानि भासस्य सन्ति। 6 रूपकाणि तस्य महाभारताश्रितानि सन्ति। पञ्चरात्रम्, ऊरुभङ्गः, दूतघटोत्कचं, दूतवाक्यं,
अन्यच्च कर्णभारम् इति महाभारताश्रितानि रूपकाणि भासस्य सन्ति। रामायणाश्रिते द्वे रूपके तस्य वर्तते, प्रतिमा अभिषेकनाटकं च। कृष्णकथामधिकृत्य कृष्णस्य बालचरित्रमधिकृत्यापि बालचरितं नाम नाटकं भासस्य। भास प्रणीतमिति प्रायो वादः ज्ञायते। महान् नाट्यकारः भासः वर्तते। स्वप्नवासव दत्तं नाम संस्कृतसाहित्यस्य सर्वश्रेष्ठेषु नाटकेषु अन्यतमं वस्तुतः। तत्र यादृशं गहनं चित्रणं प्रेमसम्बन्धस्य विहितः भासेन तत् विश्वसाहित्यस्य अनुपमनिधिः वर्तते। कापि परिकल्पना अद्भुता भासेन कृता। स्वप्नदृश्यं यत्तेन निरूपितं वर्तते। यां स्वकीयां प्रियां भार्यां मृतां मन्यते ताम् उदयनः स्वप्ने पश्यति, किन्तु सा वस्तुतः जीवति। स्वप्ने विलोक्यमाना या तथा कथितरूपेण दिवंगता प्रिया भार्या सा साक्षादपि स्वप्नद्रष्टुः तस्मिन्नेव कक्षे उपस्थिता। अयं च स्वप्ने ताम् आह्वयति, इयं च साक्षात् उत्तरयति इति अत्यन्तमेव मार्मिकं दृश्यं, कारुणिकं दृश्यं भासेन तत्र निरूपितं। संवादानां या भङ्गी वर्तते भासे सापि अद्वितीया। विनोदगर्भिताः संवादाः वा स्युः, कारुणिका वा संवादाः स्युः, कथावस्तुना यादृशं संगठनं तदपि भासस्य तुलाम् अन्यः कश्चन तया धिया आरोढुं न शक्नुयात्। नाट्यभाषायाः यद् वस्तुतः स्वरूपं वर्तते भासे, यादृशी नाट्यभाषा भासेन अत्यन्तमेव समीचीना प्रायोजी। सापि परस्तात् नाट्यकारैः तादृशी नाट्यभाषायाः निपुणता नैव कदाचित् प्रदर्शिता इति अस्माभिः विलोक्यते। स्वप्नवासव दत्तं प्रतिज्ञायोगन्तरायणं च एतयोर्द्वयोः रूपकयोस्तु संस्कृतनाट्यस्य कापि पराकाष्ठा अस्माभिः अवलोक्यते। अनन्तरं कालिदासः तस्य रूपकत्रयं प्रसिद्धमेव वर्तते। कालिदासे समागते संस्कृत साहित्ये सर्वथा नववसन्तावतारः सञ्जातः। तेन यत्किमपि लिखितं तत् सर्वथा नूतनं। तत्र सर्वः नवोन्मेषः तेन विहितः। मालविकाग्निमित्रं प्रथमं रूपकं। भासस्य तादृशः महिमा विजृम्भते कालिदासस्य काले, यत् प्रथितयशां भाससौमिल्य कविपुत्रादीनां सत्सु प्रबन्धेषु कथं नूतनस्य कवेः कालिदासस्य क्रियायां बहु मानः इति सूत्रधारं पृच्छति मालविकाग्निमित्रस्य प्रस्तावनायां पारिपार्श्विकः। कालिदासश्च सूत्रधारमुखेन प्रत्याख्यानं करोति यत् पुराणमित्येव न साधु सर्वम्। अतएव भासस्य वस्तुतः किञ्चित् प्रत्याख्यानमपि अत्यन्तमेव गूढव्यञ्जनागर्भशैल्या समग्रेऽपि मालविकाग्निमित्रे कालिदासेन कृतम्। अपनुतिशैलीमादाय तेन सर्वत्र भासः निषिद्धः। यद्यद् भासेन कृतं तस्य निषेधं कृत्वा किमपि नूतनमहं करोमि इति काचन नवीना दृष्टिः तस्य वर्तते। भासे किं वर्तते यत् नायिका ज्येष्ठां नायिकां प्रति तथा अनुरक्ता यद्या षोडशी अत्यन्तं रूपवती चारुतरा अधिकं शीलवती या नववधूः वर्तते तां प्रति दृष्टिमपि नैव निपातयति। पद्मावतीं प्रति पद्मावती बहुमता मम यद्यपि रूपशीलमाधुर्यैः वासवदत्ता बद्धं न तु तावन्मे मनोहरति इति उदयनः नायिका स्वप्नवासवदत्ते कथयति। सकृत् वासवदत्तायां मनो निबद्धम्। इदानीं विवाहः कथञ्चित् विवशतया कारितः अमात्यैः आग्रहः कृतः। वासवदत्ता दिवंगता इति यथा असौ जानाति, अतएव कथञ्चित् विवाहाय असौ प्रवृत्तः, किन्तु पद्मावतीं प्रति तस्य रागः न सञ्जायते। मनस्तु वासवदत्तायां निबद्धम्। एतत् सर्वम् अत्यन्तमेव भावसङ्कुलं जगत् कालिदासेन परिवर्तितं। कालिदासेन प्रदर्शितं यत् अयं यथार्थो न भवति। प्रायशः
यथार्थस्तु अयं भवति यत् या ज्येष्ठा नायिका भवति तस्या उपेक्षां कृत्वा नायिका षोडशीं नवयौवनां प्रति आकृष्यते। मालिकाग्निमित्रे इदं वस्तु तेन प्रतिपादितम् अत्यन्तमेव यथार्थचित्रणम् अन्तःपुरकलहस्य विहितः सूना परिसर इव गृध्रः आमिषलोलुपो भीरुश्च भवान् इति विदूषकः नायकस्य समक्षमेव तं शब्दयति, तं कथयति। भवान् गृध्र इव लोलुपः आमिषलोलुपः वर्तते इति विदूषकः कथयति। एतादृशः यथार्थः ऐतिहासिकी दृष्टिरपि तत्र कथं पुष्यमित्रः अश्वमेधं करोति, अग्निमित्राय स्वपुत्राय सन्देशं प्रहिणोति, कथं विदर्भदेशेन विदिशा नगर्याः सम्बन्धाः सन्ति इति यादृश्यः स्थितयः सन्ति। प्रत्यक्षविलोकिताः स्थितयः कालिदासेन मालविकाग्निमित्रे चित्रिता ऐतिहासिकी पृष्ठभूमिः वर्तते, प्रणयकथापि वर्तते। अन्तःपुरे यत्किमपि अन्तर्द्वन्द्वः जृम्भते तस्यापि चित्रणं वर्तते। विक्रमोर्वशीयं ततोपि उन्नततरां भूमिम् आरोहति। तत्र प्रणयस्य कीदृशः आवेगः, कीदृशी गहनता अत्यन्तमेव कल्पनाढ्येन विधिना कालिदासेन निरूपिता। शाकुन्तलं तु कालिदासस्य सर्वस्वं, संस्कृतनाट्यस्यापि सर्वस्वं वर्तते इति भासानन्तरं कालिदासः कश्चन महान् नाट्यकारः प्रादुर्भूतः। अन्तरा भासं कालिदासं च सुबन्धुर्नाम कश्चन नाट्यकारः आसीत्। तस्य नाट्यं नैव प्राप्यते, तस्य रूपकं नैव प्राप्यते। उल्लेखः अभिनवगुप्तेन विहितः। बिम्बसारस्य अमात्यः सुबन्धुः आसीत्। नाट्यशास्त्रग्रन्थोऽपि तेन प्रणीतः आचार्यः आसीत्। वासवदत्ता नाट्यपारा वा इति काचन नाट्यरचना तेन विहिता। तस्यां नाट्यरचनायाम् अद्भुता कापि परिकल्पना सुबन्धुना विहिता यत् स्वप्नानन्तरं स्वप्नः इति स्वप्नायितदृश्यं तेन अद्भुतं दृश्यं तत्र निरूपितमासीत्। तस्य वर्णनम् अभिनवगुप्तेन कृतं, किन्तु समग्रा नाट्यकृतिः अस्माभिः नैव प्राप्यते। तो इयं स्थापनाकालस्य इयं गतिर्वर्तते। यद् बहवः नाट्यकाराः कदाचित् प्रादुरभवन्, बहूनां कृतयः विलुप्ताः, भासस्य कालिदासस्य च कृतयः अस्माभिः प्राप्यन्ते। अनन्तरं च उद्भवकालस्य, स्थापनाकालस्य च अनन्तरं तृतीयः कालः समृद्धिकालः, यत्र संस्कृतनाट्यस्य, संस्कृतरूपकसाहित्यस्य कश्चन प्रकर्षः अस्माभिः विलोक्यते। रूपकसाहित्यस्य नानाविधाः अपि विकसिताः। स्थापनाकाले अस्माभिः दृश्यते यत् समोकारः भरतेन प्रयोजितः, डिमः प्रयोजितः। अनन्तरं च भासेन कानिचित् रूपकाणि लिखितानि, कालिदासेन नाटकान्येव प्रणीतानि। मालविकाग्निमित्रमपि नाटकं, विक्रमोर्वशीयं तु त्रोटकम् इति कथ्यते, शाकुन्तलं नाटकं। दशरूपकाणां सर्वाः अपि विधाः नैव दृश्यन्ते स्थापनाकाले, किन्तु अयं यः समृद्धिकालः ईसानन्तरं प्रथमायाः सहस्राब्दी संस्कृतनाट्यस्य समृद्धिकाल इति व्यपदिष्टा मया। तस्मिन् नाटकं, प्रकरणं, भाणः, समौकारः, डिमा, ईहा, मृगः, अङ्कः, वीथि, प्रहसनं प्रायशः सर्वाणि रूपकाणि विरच्यन्त नाट्यकारैः। यतोहि अत्यन्तमेव महत्त्वपूर्णं कृतिचतुष्टयं यत् प्राप्यते तत्तु चतुर्णां भाणानां समाहारः, संकलनं वा चतुर्वाणी इति कथ्यते। गुप्तकाले प्रायशः चतुर्भाण्या भाणाः विरचिताः इति मन्यते। अनन्तरं च मृच्छकटिकं प्रकरणं, नाटकं, नाटकानन्तरं प्रकरणं। नाटकेषु धीरोदात्तः क्षत्रियः
कश्चन देवो वा नायकः भवति, किन्तु प्रकरणे तु मध्यमवर्गीयानि पात्राणि भवन्ति। अमात्यः, ब्राह्मणः, कश्चन विप्रो वणिक् वा नायकः स्यात्। यथा मृच्छकटिके चारुदत्तः ब्राह्मणः वर्तते, विप्रः वर्तते, किन्तु सार्थवाहः वर्तते, वाणिज्यं करोति इति एतादृशः नायकः। कथा अत्यन्तमेव सामाजिकं स्वरूपं प्रस्तौति, सामाजिक्यः स्थितिः निरूपयति। प्रकरणे मुद्राराक्षसं नाटकं विशाखदत्तस्य। विशाखदत्तेन त्रीणि अन्यान्यपि रूपकाणि प्रणीतानि आसन्। तानि सर्वाणि अस्मिन् समृद्धिकाले ईसानन्तरं प्रथमायाः सहस्राब्दी वर्तते। तस्मिन् एते महान्तः नाट्यकाराः प्रादुर्भूताः। भट्टनारायणेन वेणीसंहारनाटकं प्रणीतं। दिङ्नागेन तस्य नाम्नि विवादः वर्तते। दिङ्नागो वा आसीत्, धीरनागो वा आसीत्, रविनागो वा आसीत्। या मातृका उपलब्धा तत्र नाम त्रुटितं वर्तते। नाग इत्येव केवलं पठितुं शक्यते। अतएव पूर्णं नामापि न नाट्यकारस्य ज्ञायते, किन्तु कुन्दमाला अत्यन्तमेव मार्मिकी कृतिर्वर्तते। संस्कृतनाट्यसाहित्यस्य कश्चन निधिर्वर्तते कुन्दमाला नाम नाटकम्। अनन्तरं प्रहसनद्वयम् अत्यन्तमेव रुचिकरं गहनदार्शनिकभावसमन्वितमपि वर्तते। यथा हास्यस्य अपूर्वा छटा, तथैव आध्यात्मिकी दार्शनिकी दृष्टिः अनुस्यूता इति एतादृशं प्रहसनद्वयं प्राप्यते। बोधायनकविप्रणीतं भगवदज्जुकं, महेन्द्रविक्रमवर्मणा प्रणीतं मत्तविलासप्रहसनं च। अनन्तरम् एकं नाटकम् अत्यन्तमेव महत्त्वपूर्णम् अभवत्, किन्तु विलुप्तं। चन्द्रगोमिना प्रणीतं। चन्द्रगोमी इति कश्चन महान् वैयाकरणः आसीत्। चान्द्रं व्याकरणं तेन प्रणीतं, किन्तु बौद्धः आसीत्। बौद्धानां वाङ्मयं बहुवाङ्मयं तेषां विलुप्तं। बौद्धानां कृते कश्चन यः प्रतीकारः वैदिकपरम्परायाम् अभवत्, तेन बौद्धसाहित्यस्य अत्यन्तमेव महत्त्वपूर्णस्यापि उपेक्षा जाता। तिब्बत भाषायां, भोट भाषायां, चीनदेशस्य चाइनीज भाषायां वा बौद्धसाहित्यस्य बहवः ग्रन्थाः चीनदेशात् समागतैः तत्र पर्यटकैः नीताः। फाह्यान्, इत्सिङ्ग प्रभृतिभिः अन्यैश्च ते तत्र संरक्षिताः। तेषां चीनभाषायां, भोटभाषायां वा अनुवादाः कृताः। टीकाः अपि एतयोः भाषयोः प्रणीताः। ताः टीकाः आदाय मूलग्रन्थस्य पुनरुद्धारः कर्तुं शक्यते। बहवः ग्रन्थाः पुनरुद्धताः राहुल सांकृत्यायनेन। चन्द्रगोमी प्रणीतं लोकानन्दनाटकं विलुप्तं, किन्तु भोटभाषायां तस्य अनुवादः प्राप्तः। तस्य अनुवादस्यापि अस्मन्मित्रेण मिखाइल हान् महोदयेन शर्मण्यदेशवास्तव्येन शर्मण्यभाषायाम् अनुवादः कृतः। तेनैव आङ्ग्लभाषायामपि अनुवादः कृतः। सः अनुवादः मया पठितः। चन्द्रगोमी प्रणीतस्य लोकानन्दनाटकस्य अत्यन्तमेव हृद्यं निर्वध्यं नाटकं वर्तते। प्रायशः 5మే-6ठे वा शतके चन्द्रगोमी प्रादुर्बभूव। तस्य इदं नाटकं वर्तते, किन्तु संस्कृते मूलरूपं विनष्टम्। अनन्तरं च श्रीहर्षस्य 7మే शतके प्रियदर्शिका रत्नावली, नागानन्दश्च इति रूपकत्रयी वर्तते। 2 नाटिके, एकं च नाटकं। बहुभूतेः रूपकत्रयी वर्तते। तत्र महावीरचरितोत्तररामचरिते 2 नाटके, मालती माधवं च प्रकरणम्। मृच्छकटिकानन्तरम् अत्यन्तमेव न केवलं गम्भीरं मार्मिकम्, अपि तु नाट्यदृष्ट्या महत्त्वपूर्णं प्रकरणं भूतिना प्रणीतं मालती माधवम्। मुरारेरनर्घराघवम् अनङ्गहर्षमायुराजस्य रूपकद्वयं प्राप्यते। तदपि अस्मिन् समृद्धिकाले
परापतति राजशेखरस्य रूपकाणि चत्वारि रूपकाणि राजशेखरेण प्रणीतानि क्षमीश्वरस्य नाट्यद्वयम् आश्चर्यचूडामणि शक्तिभद्रस्य हनुमन्नाटकम् इति बहूनि नाटकानि प्राप्यन्ते। यावन्ति नाटकानि यावन्ति रूपकाणि वा प्राप्यन्ते ततोपि अनेकगुणितानि नाटकानि विलुप्तानि। संस्कृतस्य विलुप्तं यद् नाट्यसाहित्यमधिकृत्य शोधग्रन्थः प्रकाशितः वर्तते रामरतनपाण्डेयस्य, तत्र विवरणं प्राप्तुं शक्यते। रामकथाविषयकान्येव नाटकानि शताधिकानि नाटकानि प्रायशः विलुप्तानि। सम् ओल्ड लॉस्ट रामा प्लेस इति पुस्तकं वी राघवन महोदयस्य वर्तते। तो यावत् साहित्यं संस्कृतस्य प्राप्यते तावतः बहुगुणितं साहित्यं तु कालकवलितं। पुस्तकालयाः क्वचित् दग्धाः, क्वचित् मातृकाः विनष्टाः, क्वचित् केनचित् राज्ञैव मातृका दाहिता। एतान्यपि वर्णनानि प्राप्यन्ते। भवभूतेः महावीरचरितं दाहितं राजशेखरेण केनचित् राज्ञा 15 शतके इति वर्णनं टीकाकारैः कृतं। तत्र मया कारणं विचारितं केन कारणेन एतादृशं जघन्यं कृत्यं तेन राज्ञा कारितम्। एतादृशस्य महता नाट्यकारस्य महती कृतिः अत्यन्तमेव नवीन परिकल्पना स्पन्दिता, यत्र रामकथायाः एतादृशम् अद्भुतं नाट्यरूपं तेन चित्रितं येन प्रवर्तका सा कृतिः संजाता। भवभूतिम् उपजीव्य मुरारी प्रभृतिभिः राजशेखर प्रभृतिभिः नैकैः नाट्यकारैः रामकथाविषयकानि नाटकानि प्रणीतानि। एतादृशः मौलिकप्रतिभासम्पन्नः नाट्यकारः भवभूतिरभवत्। किन्तु तस्यापि नाट्यस्य अन्तिम अङ्कद्वयं क्षतिं नीतं। कथञ्चित् पुनरुद्धारः कृतः, दग्धशेषस्य अंशस्य कथञ्चित् पुनरुद्धारः कृतः परस्तात् इति ज्ञायते। बहु साहित्यं विलुप्तम्। एतद् यत् समृद्धिकालसोपानं वर्तते तत्र एकः नाट्यकारः मया विस्मृतः। स उपेक्षितः प्रायशः नाट्यकर्तृरूपेण अश्वघोषः। तस्य नाट्यद्वयमपि विलुप्तं। प्रकरणद्वयं तेन प्रणीतमासीत्, केवलं नाम्ना ज्ञायते प्रकरणे तस्य। शारिपुत्रप्रकरणं राष्ट्रपालचरितं च। मार्मिकी कथा वर्तते। जातककथामाश्रित्य रूपकद्वयं प्रकरणद्वयम् अश्वघोषेण प्रणीतमासीत्, किन्तु भारते विलुप्तं। तत्र चीनदेशे तिब्बतदेशे वा तत्र मातृकाः नीताः, तो तत्तद्भाषायाम् अनुवादाः कृताः आसन्, किन्तु मूलरूपं तु अश्वघोषप्रणीतस्य नाट्यद्वयस्य विलुप्तमेव संस्कृते। अश्वघोषः महाकविः, बुद्धचरितं सौन्दरनन्दं च महाकाव्यद्वयं तस्य। यथा संस्कृतमहाकाव्ये साहित्ये राराजते मणिद्वयमिव, तथैव प्रकरणद्वयमपि तस्य संस्कृतनाट्यसाहित्यस्य कश्चन निधिभूतमेव, कश्चन निधिरासीत्, किन्तु इदानीं तु न प्राप्यते। अनन्तरं चन्द्रकः इति कश्चन नाट्यकारः कल्याणेन राजतरङ्गिण्यां वर्णितः। तस्य प्रशस्तयः प्राप्यन्ते। यत् अत्यन्तमेव महनीयः नाट्यकारः चन्द्रकः आसीत्। कालिदाससदृशी तस्य नाट्यकला इति कदाचित् अस्माभिः अनुमातुं शक्यते, किन्तु तस्यापि नाट्यकृतिः नैव प्राप्यते। अनन्तरं च चतुर्वाणी यथा मया कथिता, चत्वारो बाणाः तस्यां सन्ति। तदनन्तरं मृच्छकटिकं शूद्रकस्य वर्तते। शूद्रकः कश्चन महान् नृपतिः अभवत्। तेन नाटकं प्रणीतं स्यात्, तस्मात् नाटकात् काचन परम्परा नाट्यप्रयोगस्य प्रसृता। तस्याः परम्परायाः एकं रूपं भासस्य दरिद्रचारुदत्ते वर्तते, अपरं च रूपं मृच्छकटिकं यत् प्रकरणं प्राप्यते
दशाङ्कात्मकं यत् प्रकरणं प्राप्यते, अद्भुतं प्रकरणं वर्तते, अत्यन्तमेव रोमाञ्चकरी कथा तत्र वर्तते। तत्र शूद्रकः कदा प्रादुर्बभूव इति नानामतानि सन्ति इति विषयमधिकृत्य केचन कथयन्ति यत् विक्रमादित्यस्यापि प्राक् शूद्रको नृपतिः प्रादुर्बभूव, मूलरूपं तेन मृच्छकटिकस्य प्रणीतं स्यात्, किन्तु बहुशः प्रयुज्यमानं परिवर्तितम् अभूत् इति अनुमीयते। तस्य रूपद्वयं विकसितम्, एकं रूपं दरिद्रचारुदत्ते यद् भासनाम्ना प्राप्यते, अन्यच्च रूपं मृच्छकटिके तत्र विकसितम्। अन्याः अपि रचनाः शूद्रकस्य अभवन्। शृङ्गारप्रकाशे दूत प्रकरणे भोजेन शूद्रककृतं विनयवत्युपशमनं नाम प्रकरणम् इति उल्लेखः कृतः। इदं प्रकरणमपि न प्राप्यते। मृच्छकटिके उज्जयिनी या नगरी वर्तते, सा जीवन्ती आविर्भवति अस्माकं पुरतः। उज्जयिन्याः आपणाः, उज्जयिन्याः भवनानि, गणिकायाः वसन्तसेनायाः भवनं, तस्य यत् शब्दचित्रम् अंकितं शूद्रकेण, अत्यन्तमेव रसिकः शूद्रक नृपतिः अभवत्। संगीतस्य यद् वर्णनं कृतं तेन, संगीततत्त्वम् अत्यन्तं गूढतया तेन ज्ञातं। रसिकः आसीत्, हृद्यं वर्णनमपि कृतं। संगीतस्य अनुभवः कथं भवति इति साक्षात् तत्र चित्रितं। चारुदत्ता कथम् अभवति, कथम् अनुभवति यदा रेभिलस्य गीतिं श्रुत्वा बहिरायाति, उज्जयिन्याः राजमार्गे गच्छति, संगीतं तस्य चेतसि गुञ्जति, तो गच्छामि शृण्वन्निव। यत् सत्यं विरतेऽपि गीतसमये गच्छामि शृण्वन्निव। गीतावसानं जातं, किन्तु तद् गीतं मम चित्ते गुञ्जति इति। तत् तस्य स्वरसङ्क्रमं, कीदृशः स्वरसङ्क्रमः तस्य आसीत्। एतादृशं संगीतस्य वर्णनं रसिकतया शूद्रकेण विहितम्। अन्धकारस्य वर्णनं यथा कृतं तेन अभिनयः कथं स्यात् अन्धकारस्य। सर्वः अभिनयात्मकः वर्तते प्रबन्धः, मृच्छकटिकप्रबन्धः। तत्र अत्यन्तमेव रोमाञ्चकरं नाट्यरूपं तत्र उन्मिषति। लिम्पतीव तमोङ्गानि वर्षति वाञ्जनं नभः, असत्पुरुषसेवेव दृष्टिर्विफलतां गता। अंधकारः अंगानि लिम्पति, आकाशात् अंजनवृष्टिरिव जायते इति उत्प्रेक्षा कृता पूर्वार्धे। असत्पुरुषसेवेव दृष्टिर्विफलतां गता। असत्पुरुषसेवा यथा वैफल्यं प्रयाति, तथा अस्मिन् अंधकारे दृष्टि वैफल्यं गता इति अद्भुतैव उपमा प्रायोजि। एतादृशी काव्यकला अस्य नाट्यस्य, अस्य प्रकरणस्य वर्तते। आलोकविशाला मे सहसा तिमिरप्रवेशविच्छिन्ना, उन्मीलितापि दृष्टिर्निमीलिते वान्धकारेण। एतादृशः सूचीभेद्यः अंधकारः वर्तते यद् चक्षुषी उन्मीलिते, किन्तु अंधकारेण ते पिहिते इति प्रतिभाति। एतादृशं वर्णनम् अंधकारस्य। वर्षर्तुवर्णनम् अत्यन्तमेव विस्तृतं विशदं हृद्यं निर्वद्यं च कृतं पंचमे अंके। अभिसारिकायाः स्वरूपं यद् वर्णितं, वसन्तसेनायाः प्रेम रोमाञ्चः कथं वर्णितः। चारुदत्तस्य वसन्तसेनां प्रति आकर्षणं गणिका वर्तते, किन्तु अत्यन्तमेव महानुभावता तस्याः चरित्रे शूद्रकेण साधिता। सा सर्वाणि प्रलोभनानि दूरीकृत्य न्यक्कृत्य चारुदत्तं वृणुते वसन्तसेना। अन्ततश्च कुलवधूपदं प्राप्नोति इति वस्तुचित्रितम्। एकं वस्तु तु कथावस्तुनः एका धारा वर्तते, वसन्तसेनायाः चारुदत्तस्य च प्रणयकथा। अपरा धारा नगरे क्रान्तिः भवति, राजनैतिकं तत्र
विपर्यास जातं भवति इति अत्यन्तमेव संघर्षबहुलं कथं केषाञ्चित् क्रान्तिकारिणां जीवनं वर्तते तदपि शूद्रकेण अत्र चित्रितं। पालकः कश्चन अन्यायपरायणः मूर्खः राजा वर्तते, शकारः अत्यन्तमेव घृणितः तत्र वर्तते, तस्य अधिकारी कथम् अधःपतनं वर्तते राजव्यवस्थायाः इति मार्मिकतया चित्रणं कृत्वा कथं केचन मनस्विनः जनाः शासनपरिवर्तनाय यतन्ते, अन्ततश्च ते साफल्यं प्राप्नुवन्ति इति अत्यन्तं रोमाञ्चकरी कथावस्तुद्वयं, रोमाञ्चकरं कथावस्तुद्वयं निर्व्यूढं मृच्छकटिककारेण। अतएव श्लेषगुणः अत्र वामनेन चित्रितः। तत्र घटनानां संश्लेषणं यथा विधीयते, एका घटना अपरां घटनां जनयति, तो सर्वं सूत्रबद्धम् एकस्मिन् सूत्रे नाना घटनाः तेन गुम्फिताः इति काचन कला। इयमेव कला मुद्राराक्षसकारस्य विशाखदत्तस्यापि नाट्यकृतिषु प्राप्यते। दुर्भाग्यवशात् तस्य त्रीणि रूपकाणि विलुप्तानि। अनेनैव अनुमातुं शक्यते यद् विशाखदत्तसदृशः महान् नाट्यकारः संस्कृतनाट्यसाहित्यस्य सर्वश्रेष्ठेषु रचनाकारेषु प्रथमपङ्क्तौ गण्यमानः। तस्यापि चतुर्षु रूपकेषु केवलम् एकमेव रूपकं मुद्राराक्षसनाटकं प्राप्यते। अभिसारिकावञ्चितकम्, उदात्तराघवम्, अन्यच्च देवीचन्द्रगुप्तम् इति रूपकत्रयं विशाखदत्तस्य विलुप्तम्। यानि यानि उद्धरणानि प्राप्यते एतेषां रूपकाणां, तेभ्यः अस्माभिः अनुमातुं शक्यते यद् यथा मुद्राराक्षसः ततोपि उत्कृष्टतराणि कदाचित् इमानि रूपकाणि आसन्। अद्भुतैव परिकल्पना। देवीचन्द्रगुप्तम् ऐतिहासिकं कथावस्तु आश्रित्य प्रणीतं। रामगुप्तः गुप्तनृपतिः वर्तते। सः स्वकीयां पट्टमहिषीं, स्वकीयां राज्ञीं शकाय राज्ञे दातुं तत्परो भवति। यतो हि शकराजा आक्रामति, विनिमयेन अनुबन्धेन स्वकीया राजमहिषी मह्यं समर्पणीया इति अनुबन्धं करोति। अयं रामगुप्तस्य तथा पतितः तथा कापुरुषः यत् स्वकीयां धर्मपत्नीं दित्सति तस्मै स्वप्राणानां रक्षणाय। चन्द्रगुप्तः तस्य अनुजः स्त्रीवेषं धृत्वा तस्य शिबिरे गच्छति, तं च घातयति, तं च हन्ति इति रोमाञ्चकरं वस्तु अत्र चित्रितं। तत्र कथम् अन्तर्द्वन्द्वः वर्तते राजकुले इति ये संवादाः अत्र नाट्यशास्त्रग्रन्थेषु अस्मात् नाटकात् उद्धृताः लभ्यन्ते। हेमचन्द्रेण काव्यानुशासने, अभिनवगुप्तेन अभिनवभारत्यां, रामचन्द्रगुणचन्द्रेण नाट्यदर्पणे, रामचन्द्रगुणचन्द्राभ्यां नाट्यदर्पणे, बहुषु नाट्यशास्त्रग्रन्थेषु देवीचन्द्रगुप्तस्य उद्धरणानि प्राप्यन्ते। तेन कीदृशं मार्मिकम् अत्यन्तमेव गहन जीवनबोधसम्पन्नं नाटकमिदमासीत् इति अनुमातुं शक्यते। सम्पूर्णं नाटकं न प्राप्यते। एवमेव अभिसारिकावञ्चितकं भासस्य स्वप्नवासोदत्तं यत्र पर्यवस्यति ततो अग्रे कथाम् अभिसारिकावञ्चितकं नाम रूपकम् अग्रे सारयति। यत् पद्मावती विवाहिता, पद्मावत्या विवाहः कृतः, वासवदत्तापि प्राप्ता। यां स्वकीयां प्रियां पत्नीं दिवङ्गतामिति मन्यते स्म, अत्यन्तमेव खिद्यति स्म, सा जीवति, सा प्रकटिता, आविर्भूता, सापि लब्धा। अनन्तरं पुनः नाटकम् आरभ्यते। यत् उदयनस्य कश्चन पुत्रः वर्तते,
तस्य छद्मना केनचित् वधः कृतः। उदयनस्य मनसि ये षड्यन्त्रकारिणः दुरभिसन्धिकारिणः आसन् तैः एतादृशः सन्देहः उत्पादितः यत् पद्मावत्या वधः कारितः। पद्मावती अस्मिन् दुरभिसन्धौ लिप्ता वर्तते इति विश्वासः उदयनस्य मानसे उत्पादितः। अनन्तरं च उदयनः पद्मावतीं गर्हते। पद्मावती च राजकुलं विहाय क्वचित् गच्छति, लुप्ता भवति। अनन्तरम् उदयनः जानाति यद् वस्तुतः पद्मावत्या वधः न कारितः। सः विक्षिप्त इव पद्मावतीम् अन्विष्यति इति कथावस्तु अत्र चित्रितम्। दुर्लभं वस्तु वर्तते उदयनकथापरम्परायाः। एतादृशम् इदमेव केवलं नाटकं यत् उत्तरस्वप्नवासो दत्तं, तत्र यत्र विशाखदत्तेन यत्र प्रणीतं वर्तते। एवं विशाखदत्तप्रणीतानि उदात्त राघवं नाम नाटकम् अस्मात् नाटकात् काव्यप्रकाशे अन्येषु वा ग्रन्थेषु यानि यानि उद्धरणानि प्राप्यन्ते तेभ्यः अत्यन्तमेव उत्कृष्टं अत्र स्वरूपमासीत् नाट्यस्य इति रामकथायाः किञ्चित् उज्ज्वलं रूपं तत्र नाट्यकारेण चित्रितमासीत् इति ज्ञातुं शक्यते। अनन्तरं च चतुर्भाणी अस्माभिः पूर्वं चर्चिता। बाणानां नामानि मया न कीर्तितानि। चतुर्भाणी विषये प्रशस्तिः प्राप्यते। वररुचिरीश्वरदत्तः, श्यामिलकः, शूद्रकश्च चत्वारः। एते भाणान् बभणुः का शक्तिः कालिदासस्य। वररुचि, ईश्वरदत्तः, श्यामिलकः, शूद्रकः एते चत्वारः भाणान् प्रणिन्युः। कालिदासस्यापि शक्तिः एतेषां पुरः तथा न वर्तते। भाण गुम्फने कालिदासस्य का गतिः। महान् नाट्यकारः वस्तुतः वर्तते, शाकुन्तलं प्रणेतुं शक्नोति किन्तु भाणं तादृशं प्रणेतुं न शक्नुयात् इत्यपि सत्यम्। एतेषां भाणकाराणां यादृशी भाणे गतिः। भाणस्य विधैव भिन्ना वर्तते, तत्र कलैव भिन्ना भवति। भाणस्य यादृशी रचना रीतिः वर्तते, तत्र एतेषाम् अधिकारः तादृशः वर्तते। शूद्रकस्य पद्मप्राभृतकम्, ईश्वरस्य धूर्तविटसंवादः, वररुचेः उभयाभिसारिकाः, श्यामिलकस्य पादताडितकम् इति चत्वारो भाणाः सन्ति। तत्र एकैकमपि वाक्यं चित्तं वस्तुतः प्रभावयति। एतादृशी भाषा कुतुकुतं करोति चित्ते। एतादृशी भाषा भाणभाषा वर्तते, या यथार्थभाषा वर्तते वैशिकस्य, तस्याः आभाणकाः, तस्याः शब्दावली, तस्याः भाषायाः अत्र विजृम्भते। तस्याः स्वरूपमेव किञ्चित् भिन्नं वर्तते। विटः नगरे भ्रमति, नानाजनान् असौ साक्षात् करोति। सर्वेषां पात्राणाम् अभिनयः तेनैव एकाकिना क्रियते। एकलनाट्यमिदं भवति, किन्तु अत्यन्तं सजीवं चक्षुषः नेत्राणां पुरतः परिस्फुरदिव चित्रम् असौ विटः निरूपयति, शब्दैः स्वकीयैः अङ्कयति इति एतादृशी कला भाणस्य वर्तते। अधिकम् उदाहरणं नैव ददामि, यतोहि कालातिपातः जायेत। लोकानन्दनाटकस्य मया चर्चा कृतैव वर्तते। श्रीहर्षेण लोकानन्दात् वस्तुतः प्रभावः गृहीतः। लोकानन्दनाटकं चन्द्रगोमिनः तस्य उपजीव्यं वर्तते श्रीहर्षस्य नागानन्दस्य कृते। प्रियदर्शिका रत्नावली इति द्वे नाटिके तेन प्रणीते। नागानन्दनाटकं तेन प्रणीतम्। बौद्धदर्शनं, बुद्धस्य करुणाभावः अस्मिन् नागानन्दनाटके विशिष्य चित्रितम्। जीमूतवाहनस्य या कथा वर्तते बौद्धसाहित्ये, तां कथाम् आदाय नागानन्दनाटकं श्रीहर्षेण प्रणीतम्। रत्नावली, प्रियदर्शिका च इति द्वे नाटके ये श्रीहर्षस्य वर्तेते। कान्यकुब्ज नरेशः श्रीहर्षः 7मे शतके कान्यकुब्जं शास्ति स्म। महामहिमशाली
नृपतिर्वर्तते। प्रायशः समग्रेऽपि उत्तरभारते तस्य शासनम् आसीत्। बाणभट्टः तस्य शासनकाले तस्य समसामयिकः अभवत्। बाणभट्टेनापि मुकुटताडितकम् इति रूपकं महाभारताश्रितं प्रणीतमासीत्। तदपि रूपकं विलुप्तं वर्तते। रत्नावली सदृशमेव रत्नं किमपि वर्तते संस्कृतनाट्यसाहित्ये। अनन्तरं कौमुदी महोत्सवः इति विज्जिकया प्रणीतम् ऐतिहासिकं कथावस्तु आदाय नाटकं वर्तते। वेणीसंहारनाटकम् अत्यन्तमेव प्रसिद्धं वर्तते। 8मे शतके भट्टनारायणेन प्रणीतम्। अत्र ओजस्विनः संवादाः वर्तन्ते। महाभारताश्रितं कथावस्तु वर्तते 6 अङ्केषु। सूतो वा सूतपुत्रो वा यो वा को वा भवाम्यहं दैवायत्तं कुले जन्म मदायत्तं तु पौरुषम् इति कर्णस्य उक्तिः वर्तते। चञ्चद्भुजभ्रमितचण्डगदाभिघात सञ्चूर्णितोरुयुगलस्य सुयोधनस्य स्त्यानावनद्धघनशोणितशोणपाणिः उत्तंस इष्यति कचांस्तव देवि भीमः इति भीमेन प्रतिज्ञा कृता। यद्दुःशासनस्य जङ्घाद्वयं चूर्णीकृत्य दुर्योधनस्य जङ्घाद्वयं चूर्णीकृत्य दुःशासनस्य उदरं विदार्य रक्तं तत्र निपीय तेनैव रक्तेन लिप्ताभ्यां हस्ताभ्यां तव कचान् अहं संहरिष्यामि इति या प्रतिज्ञा, सा प्रतिज्ञा अत्र निर्व्यूढा। अतएव वेणीसंहार इति नाम संज्ञा नाटकस्य विहिता वर्तते। भाषायाः कापि प्रौढिः, नाट्य संघर्षस्य कापि परिणतिः वेणीसंहारे भट्टनारायणेन प्रादर्शि। कलञ्जरपतिः भीमटः 5 नाटकानि प्रणीतवान्। स्वप्नदशाननं तत्र प्रसिद्धं नाटकम् आसीत्। अस्यापि 5 रूपकाणि विलुप्तानि। मनोरमा वत्सराजः कश्चन उदयनकथाश्रितः अस्य नाटकः। स्वप्नदशाननम् इति रामायणकथाश्रितः अस्य नाटकः आसीत्। किन्तु भीमटस्य प्रशस्तया प्राप्यन्ते। तैः ज्ञायते यद् अयम् अत्यन्तमेव प्रशस्तः कश्चन नाट्यकारः, प्रशंसितः नाट्यकारः आसीत्। भगवदज्जुकं मत्तविलासप्रहसनं च इति प्रहसनद्वयम् अत्यन्तमेव महत्त्वपूर्णं वर्तते। यथा मया कथितं बोधायनकविना प्रणीतं भगवदज्जुकं महेन्द्रविक्रमवर्मणा 7मे शतके प्रणीतं मत्तविलासप्रहसनं। राजा महेन्द्रविक्रमवर्मा सिंहविष्णोः पुत्रः आसीत्। काञ्च्यां 7मे शतके शास्ति स्म। तस्य शिलालेखाः प्राप्यन्ते। एतत् प्रकरणद्वयम् अत्र मौलिकी कल्पना उभयोः प्रकरणयोः कापि विशिष्टैव वर्तते। परकायप्रवेशस्य अभिप्रायः भगवदज्जुके मत्तविलासे च कापालिक पाशुपतसाधकाः कीदृशम् आचरणं तेषां वर्तते इति यथार्थदृष्ट्या चित्रितम्। किन्तु हास्येन समन्वितम् आध्यात्मिकं तत्त्वम् अत्र उभयोः रूपकयोः निरूपितम् इति वैशिष्ट्यं किमपि वर्तते। मायुराजसमो यज्ञे नान्यः कलचुरिः कविः। अनङ्गहर्षमायुराजस्य तापसवत्सराजम् इति अत्यन्तं मार्मिकं रूपम् उदयनकथाश्रितं वर्तते। तत्र प्रेम्णः गहनानुभूतिः उदयनं वासवदत्तां चाश्रित्य मायुराजेन निरूपिता। एवमेव उदात्तराघवम् इति रामायणकथाश्रितं नाटकमपि अत्यन्तम् उदात्तं भव्यम् अस्य मायुराजस्य अनङ्गहर्षस्य वा वर्तते इति। भवभूतेः का कथा। भवभूतिस्तु कालिदासानन्तरं कश्चन शिखरः वर्तते संस्कृतनाट्यसाहित्यस्य। महतां मीमांसकानां कुले असौ सञ्जातः। अत्यन्तं भावुकः कविः। कारुण्यस्य तेन तरङ्गिणी कापि प्रवाहिता। उत्तररामचरितं, मालतीमाधवं, महावीरचरितम् इति 3 रूपकाणि अस्य वर्तन्ते। प्रेयो मित्रं बन्धुता वा समग्रा सर्वे कामाः शेवधिर्जीवितं वा स्त्रीणां भर्ता धर्मधाराश्च पुंसाम् इत्यन्योन्यं वत्सयोर्ज्ञातमस्तु इति प्रेम्णः स्वरूपं
अद्वैतं सुखदुःखयोरनुगतं सर्वास्वस्थासु यत् विश्रामो हृदयस्य यत्र जरसा यस्मिन्नहार्यो रसः कालेनावर्णात्यात् परिणते स्नेहसारे स्थितं भद्रं प्रेम सुमानुषस्य कथमप्येकं हि तत् प्राप्यते। काव्यकलापि यथा प्रकर्षम् आरूढा तथैव नाट्यकलापि भवभूतेः इति उत्तरे रामचरिते भवभूतिर्विशिष्यते। कीदृशं निसर्गस्वरूपं भवभूतिना वर्णितम्। अत्यन्तं जीवन्ती प्रकृतिः निसर्गसृष्टिः उत्तरे रामचरिते तेन निरूपिता। एते ते कुहरेषु गद्गदनदत् गोदावरी वारयो मेघालम्बितमौलिनीरशिखरा क्षोणीभृतो दाक्षिणाः अन्योन्यप्रतिघातसङ्कुलचलत् कल्लोलकोलाहलैरुत्तालास्तैमे गभीरपयसः पुण्याः सरित्सङ्गमा। यादृशं दृश्यं तादृशी एव नृत्यन्ती भाषा, तादृशी एव पदावली स्फुरति, तादृशं दृश्यं मूर्तं भवति इति काचन सिद्धिः भवभूतेः काव्यकलायां तथैव नाट्यकलायामपि वर्तते। एतस्मिन् मदकलमल्लिकाक्षपक्षः व्याधूतस्फुरदुर्दण्डपुण्डरीकाः बाष्पाम्ब परिपतनोद्गमान्तराले दृष्टाः कुलैनो मया विभागाः। रामः स्मरति यत् पंपा सरोवर तीरे अहं स्थितः, तत्र श्वेतकमलानि पश्यामि, तानि श्वेतकमलानि नीलकमलानि मां प्रतीयन्ते। कथं? यतोहि चक्षुर्भ्यां बाष्पं प्रवहति, तो बाष्पस्य यः पटः चक्षुषा सम्मुखं नेत्रगोलकयोः बाष्पपटः वर्तते, तो तस्मात् पटात् अवलोक्यमानानि श्वेतकमलानि नीलकमलानि प्रतीयन्ते इति वैज्ञानिकं किमपि तत्त्वं वर्तते। कथं श्वेतवर्णः नीलवर्णः विलोक्यते यदि प्रिस्मद्वारेण तथा अवलोक्यते, तो एतादृशम् अद्भुतं वर्णनं चित्रवीथि परिकल्पना या कृता, अद्भुतैव परिकल्पना। यथा भासस्य स्वप्नदृश्यम् अप्रतिमं वर्तते तथैव भवभूतेः उत्तररामचरिते चित्रवीथि दृश्यं। समग्रापि रामकथा चित्रद्वारेण संक्षेपेण निरूपिता। अनन्तरं च उत्तररामचरितं कथम्? उत्तररामचरितसदृशं रूपकं तु अप्रतिमं वर्तते, तादृशं रूपकम् अन्यन्नास्ति। यद् रामस्य गहना वेदना सीता परित्यागानन्तरं तस्य अनुतापः, पश्चात्तापः, अपराधबोधः, कथम् अन्ये ये सन्ति चरित्रजनाः अस्मिन् नाटके ते क्वचित् राममपि आक्षिपन्ति। तो रामस्य कारुणिकं यत् स्वरूपं वर्तते, तस्य वेदनानुभूतिः, तस्य चित्रणे भवभूतिः यथा पटुः तथा अन्यः कश्चन कविर्न अवलोक्यते इति। प्रेम्णः अनुभूतिरपि यथा गहनतया मालती माधवे उत्तररामचरिते वा चित्रिता, तादृशी परिकल्पना उत्प्रेक्षाः भवभूतिना विहिताः सन्ति। लीनेव प्रतिबिम्बितेव लिखितेव उत्कीर्णरूपेव सा प्रत्युक्तेव च वज्रलेपघटितेवान्तर्निखातेव च सा नश्चेतसि कीलितेव विशिखैश्चेतो भुवः पञ्चभिः चिंता संतति तंतु जाल निबिड़ स्यूतेव लग्ना प्रिया इति। प्रेम्णा अनुभूति कथम प्रिया चेतसि वस्तुतः क्वचित् लीना, क्वचित् प्रतिबिंबिता, क्वचित् उल्लिखिता, क्वचित् उत्कीर्णा, क्वचित् प्रत्युक्ता, क्वचित् वज्रलेपेण तत्र संश्लेषिता प्रतिभाति नायकस्य अनुभूति, क्वचित् कीलिता प्रतिभाति। केन कीलिता? चेतो भुवः पंचभिः सहायकैः कीलिता वर्तते। चिंता संतति तंतुजाल निबिडस्यूता सा मम अंतसि वर्तते इति माधवः कथयति। स्मृति यः व्यभिचारी भावः, तस्य कथम् उत्थानं पतनं, स्मृतीनाम् आवर्तनं विवर्तनम् इति मालती माधवे उत्तररामचरिते च भवभूतेन तत्र निरूपितं। शब्दावली अत्यन्तमेव नवीना क्वचित् स्फुरति भवभूतौ। सा क्षीरकण्ठकं वत्सं वृषस्यन्ति न लज्जिता। एतादृशाः आभाणकाः शूर्पणखायाः कृते कथितं क्षीरकण्ठकं वत्सं वृषस्यन्ति न लज्जिता इति तु अन्यस्यां भाषायाम् एतादृशाः प्रयोगाः अपि न सम्भाव्येरन् इति। भवभूतेरनन्तरं मुरारी कविः अनर्घराघवं नाटकं प्रणीतवान्। तत्र पाण्डित्यं प्रौढिप्रकर्षः
रामकथायां नवीनाः परिकल्पनाः अपि यथा भवभूतिना महावीरचरिते कृताः समग्रमपि रामकथा परिदृश्यं तेन रूपान्तरितं संघर्षः कथं भवति रामरावणपक्षयोः इति तत्र चित्रयितुं तेन नवीना एव कथावस्तु परिकल्पना विहिता। मुरारी तेन प्रभावितः। अनर्गराघवमपि उत्कृष्टं नाट्यं वर्तते भाषाशैलीदृष्ट्या रूपकदृष्ट्या। अतएव मुरारी भवभूतिमपि अतिशेते। मुरारीपदचिन्ता चेत् तदा माघे रतिं कुरु मुरारीपदचिन्ता चेत् तदा माघे रतिं कुरु इति यमकालङ्कारद्वारेण मुरारी प्रशस्तिः विधीयते। मुरारीपदचिन्तायां भवभूतेस्तु का कथा भवभूतिं परित्यज्य मुरारी मुररी कुरु